योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु। योऽसौ वज्रधरो देवः नक्षत्राणां प्रभुर्मतः सहस्रनयन शक्रः ग्रह पीड़ां व्यपोहतु।